भक्तिसार कुलशेखर योगी वाहान् भक्ताङ्ग्रेण परकाल यतीन्द्र मिश्रान् श्रीमत्पराङ्कुशमुनिं प्रणतोऽस्मि नित्यम् व्यासं वसिष्ठनप्तारं शक्ते पौत्रमकल्मषम् पराशरात्मजं वन्दे सुखदातं तपोनिधिम् उपबृंहितदेवाय नमो व्यासाय विष्णवे सारजनज्जनस्याजो कुर्वन् गीतामृतं दतो लोकत्रयोपकाराय तस्मै कृष्णात्मने नमः प्रपन्नपारिजाताय वेत्रतोत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतनिधे नमः करकमलनिदर्शितात्ममुद्रः परिकलितो न तपरिभरचूडः इतरकरगृहीतवेत्रगोत्रः मम विसन्निधिमातनोतु सौरिः अग्रे कृत्वा कमपि शरणं जानुनैकेन तिष्ठन् पश्चात्पादं प्रणयलपत्राक्षं पुण्यश्रवणकीर्तनम् वासुदेवं जगद्योनिं नौमि नारायणं हरिम् कृष्णाय यादवेन्द्राय ज्ञानमुद्राय योगिने नाराय रुक्मिणीसाय नमो वेदान्तवेदिने अर्जुनयोगो नाम प्रथमोऽध्यायः प्रारम्भः धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुष्संजय उवाच दृष्ट्वा तु पाण्डवानीकं योढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत् तस्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं च मूढां द्रुपदपुत्रेण तव शिष्येण धीमता अग्रसूरा महेश्वासा भीमार्जुनसमायुधि युधानो विराटश्च दुर्बलश्च महारथः कृष्णकेतुश्चेकितानः काशीराजश्च वीर्यवान् भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तस्तदेव च अन्ये च बहवः शूरा भरते त्यक्तजीविताः नानासहस्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं च जगेश बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यदा वागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं कुरु रुद्रपितामहः सिंहनादो विलभ्य च शङ्खं दद्मो प्रतापवान् ततः शङ्काश्च वीर्यश्च पणवानकगोमुखाः सहस्रैवाभ्यहन्यन्त सहस्रस्तुमिलो भवतु ततश्चैते हयैर्युक्ते महति स्यन्दने स्थितो मानवा पाण्डवश्चैव दिव्यं शङ्खौ प्रदध्मतुः पाण्ड्यजन्यं ऋषिकेश देवदत्तं धनञ्जयः दत्तो महाशङ्खं भीमकर्मानुगोचरः राजा कुन्तीपुत्रो युधिष्ठिरः देवस्य सुघोषो मणिपुष्पको चरणेश्वरः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकीश्च राजः पदेया च सर्वतः पृथिवीपते सौभद्रश्च महाबाहु शङ्खान् दद्मो राष्ट्राणां हृदयानि विदारय
कच्चिदेनम् आश्चर्यवत्वरति तदैव चान्यः नित्यमहर्जोऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि नत्वं शोचितुमर्हसि स्वधर्ममपि चावेद न विकम्पितुमर्हसि यदुच्चया सोपपन्नं स्वर्गद्वारमपावृतं अथ चेत्तमिमं धन्यं संग्रामं न करिष्यसि अकीर्तिं चापि भूतानि कलयिष्यन्ति ते क्रिया गयाद्रणादुपरतं मन्यन्ते त्वामहारथा बहून् वदिष्यन्ति तवाहिताः अतो वा प्राप्यसे स्वर्गं जित्वा वा मोक्षसे मही सुखदुःखे समे कृत्वा लाभालाभौ जयाजयो व्यवसायात्मिका बुद्धिः एकेह कुरु नन्दन यामिमां पुष्पितां वाचं प्रवदन्त विमर्शितः कामात्मानः सर्वपरा जन्म कर्म फलप्रदा भोगैश्वर्य प्रसक्तानां तया प्रवृतचेतसा त्रैगुण्यविषया वेदादिस्त्रैगुण्यो भवार्जुना यावानन्द उदपाने सर्वतः संवृतोदके सर्वेषु वेदेषु ब्रह्मणस्य कर्माणि संगं त्यक्त्वा धनञ्जया सिद्धसिद्ध्यो समो भूत्वा समत्वं योगमुच्यते दूरेण कर्म बुद्धियोगात् धनञ्जया बुद्धौ शरणमन्विष्य कृपणा फलहेतवः बुद्धियुक्तो जहातीह उभेषु स्मृतदुष्कृते तस्मात् योगाय युज्यस्व योगिनः जन्मबन्धविनिर्मुक्ता पदं गच्छन्ति नामयम् यदा देवो कलिलं बुद्धिं व्यतिचरिष्यति तदा तस्मासि निर्वेदं सोत्तव्यस्य च विपरिपन्नादे यदा सा सति निश्चला समाधातदा बुद्धिः तदा योगमवाप्स्यसि अर्जुन उवाच चिरप्रज्ञस्य पापाः समाविष्टस्य केशवा बुद्धिः किं पराजेत किमासीत व्यजेतहि भगवान् उवाच यजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्ततोच्यते सुखेषु विरमणः सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थितधीर्मुच्यते यत्सर्वत्रानविस्नेहः तत्तः प्राप्य शुभाशुभम् नापि नन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं पूर्णोगानेव सर्वसः इन्द्रियाणि विषया विनिवर्तन्ते निराहारस्य देहिनः परं दृष्ट्वा ततो ह्यपि कौन्तेय पुरुषस्य विवर्जितः इन्द्रियाणि प्रमादीनि हरन्ति प्रथमं तस्य प्रज्ञा प्रतिष्ठिता यानि सा सर्वभूतानां तस्यां जागर्ति संयमी यस्यां जागर्ति भूतानि सा निशा पश्यतो मुनिः आपूयमानामचलप्रदिष्टं समुद्रमाप प्रविशन्ति यद्वतो विहाय कामान् यः सर्वान् पुमान् चरति निःस्पृहः निर्ममो निरहङ्कारः एषा ब्राह्मी स्थितिर्प्राप्ता नैनां प्राप्य विमुह्यति श्यामन्तकालेऽपि ब्रह्मनिर्वाणमुच्यते एषा ब्राह्मी स्थितिर्प्राप्ता नैनां प्राप्य विमुह्यति श्यामन्तकालेऽपि ब्रह्मनिर्वाणमुच्यते ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे साङ्ख्ययोगो नाम द्वितीयोऽध्यायः समाप्तः श्रीकृष्णार्पणमस्तु कर्मयोगो नाम तृतीयोऽध्यायः अर्जुन उवाच जय श्रीजयकर्मणस्ते मता बुद्धिर्जनार्दन कर्मणि घोरेणां योजयसे सवा जय श्रीजयकर्मणस्ते मता बुद्धिर्जनार्दन कर्मणि घोरेणां योजयसे सवा
సంభవః యజ్ఞాద్భవతి పర్జన్యో యజ్ఞకర్మ సముద్భవः కర్మ బ్రహ్మోద్భవం విద్ధి బ్రహ్మాక్షర సముద్భవం తస్మాత్ సర్వతరం బ్రహ్మ నిత్యం యజ్ఞే ప్రతిష్ఠితం దేవం ప్రవర్తితం చక్రం నానువర్తయతి హయః ఆరోమో మోహం పార్థ జీవతే యస్మాత్ ప్రతిరేకస్య ఆత్మకృత్యస్య మానవః ఆత్మన్యేవ చ సంతుష్టः తస్య కార్యం న విద్యతే ఏవ తస్య కృతేనాతో నాకృతే నేహ కశ్చన సర్వగుణేషు సకలకార్యం కర్మ సమాచర కర్మణేవి సంసిద్ధం ఆసితా జనకాదయః లోకసంగ్రహమేవాపి సంసిద్ధం కర్మణి యజ్ఞదాతరతి శ్రేష్టః తత్తదేవేతరో జనః నమే పార్థాస్తి కర్తవ్యం త్రిషు లోకేషు కించన యదిహ్యహం న వర్తేయం జాతు కర్మణ్యతన్వితః మమ వర్తానువర్తంతే మనుష్యా పార్థ సర్వశః ఉస్సీదేయురి మే లోకా న కుర్యాం కర్మ చేదహం సంకరస్య కర్తస్యాముపార్యామి మాతదా కర్తా కర్మణ్య విద్వాంసో యథా కుర్వంతి భారత న బుద్ధిభేదం జనయేత జ్ఞానం కర్మ సంగినాం పోషయేత్ సర్వకర్మాణి విద్వాన్ యుక్తః సమాచరన్ త్రిగుణే క్రియమాణాని గుణైః కర్మాణి సర్వశః అహంకార విమూఢాత్మా కర్తాహమితి మన్యతే తత్త్వవిత్తు మహాబాహో గుణకర్మ విభాగయో గుణः గుణేషు వర్తంతే ఇతి మత్వా న సజ్జతే త్రిగుణే గుణసమ్మూఢా సజ్జన్తే గుణకర్మసు సర్వాణి కర్మాణి సన్యస్యాత్మచేతసా ఏ మే మతమిదం నిత్యం అనుతిష్టంతి మానవాః ఏ చేతదభ్యసూయంతో నానుతిష్టంతి మే మతం సదృశంచేతతే స్వస్య ప్రకృతే జ్ఞానవానపి ఇంద్రియస్యేంద్రియస్యాదే రాగద్వేషో వ్యవస్థితో శ్రేయాంస్వధర్మో విఘ్నా పరధర్మాస్వ నిష్ఠితా అర్జునోవాచ అతకేన ప్రయుక్తోऽయం పాపం చరతి పురుషः అనిత్యం న విరాశేయ పరాజీవయోషः
कवयोऽप्यत्र मोहिताः कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे सुभाः कर्मणो बोद्धव्यं बोद्धव्यं च विकर्मणः कर्मण्य कर्मण्यः पश्येत कर्मणि च कर्मयः सर्वे समारम्भा कामसङ्कल्पवर्जिताः कर्मफलासङ्गं नित्यतुर्तो निराश्रयः सिद्धात्मा त्यक्त सर्वपरिग्रहः सन्तुष्टो द्वन्द्वातीतो विमत्सरः यतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नो ब्रह्मणाहुतं दैवमेवापरे यज्ञं योगिनः पर्युपासते लोकादीनीन्द्रियाण्यन्ये संयमाग्निषु जुह्वति कर्माणि प्राणकर्माणि चापरे द्रव्ययज्ञा तपो यज्ञा योगयज्ञा सदा परे प्राणं प्राणे पानं तदा परे अमरे नियताहारा प्राणान् प्राणेषु जुह्वति यज्ञतिष्ठामृतभुजो यान्ति ब्रह्म सनातनम् एवं बहुविधा यज्ञा विदता ब्रह्मणो मुखे श्रेयान् द्रव्यमयाद्यज्ञा ज्ञानयज्ञः परन्तपः तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया यज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव अविचेतसि पापेभ्यः सर्वेभ्यः पापकृत्तमः यदेदांसि समिद्धोऽग्निः भस्मसात् कुरुते अर्जुन ज्ञानेन सदृशं पवित्रमिह विद्यते श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः श्रद्धानश्च संशयात्मा विनश्यति योगसंन्यस्त कर्माणं ज्ञानसञ्चिन्न संशयम् तस्मादज्ञानसम्भूतं हृदं ज्ञानासिनात्मनः तस्मादज्ञानसम्भूतं हृदं ज्ञानासिनात्मनः श्रीकृष्णार्पणमस्तु कर्मसन्न्यासयोगो नाम पञ्चमोऽध्यायः प्रारम्भः अर्जुन उवाच सन्न्यासं कर्मणां कृष्ण पुनर्योगं च संससि सन्न्यासं कर्मणां कृष्ण पुनर्योगं च संससि श्रीभगवानुवाच सन्न्यासं कर्मयोगश्च निःश्रेयसकरावुभौ सन्न्यासी यो न द्वेषं न काङ्क्षति साङ्ख्ययोगो पृथग्बाला प्रवदन्ति न पण्डिताः यस्साङ्ख्ये प्राप्यते स्थानं तद्योगैरपि गम्यते सन्न्यासस्तु महाबाहो दुःखमाप्तुमयो गतः योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः नैव किञ्चित् करोमीति युक्तो मन्ये
भवितो अस्यं शृण्वन् सुसं यज्ञम् अस्यं गच्छन् स्वपन् स्वसन् प्रलपन् विसृजन् रोढं उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्ते इति धारयन् ब्रह्मण्यादाय कर्माणि संज्ञं त्यक्त्वा करोति यः विवेकेन पापेन पद्मपत्रमिवाम्बसा कायेन मनसा बुद्ध्या केवले इन्द्रियैरपि योगिनः कर्म कुर्वन्ति संगं त्यक्त्वा प्रशुद्धये कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् कामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वसि नवद्वारे पुरे देहि नैव कुर्वन्न कार्यं न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते नानत्ते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेन ज्ञानं दैर्यं यज्जगत्तवः ज्ञानेन तदज्ञानं येषां नासितमात्मनः येषामादिप्रज्ञानं प्रकाशयति तत्परं तद्बुद्धय तदात्मानः तन्निष्ठा सत्परायणः अत्यन्तपुनरावृत्तं ज्ञाननिर्धूतकल्मषः विद्याविनयसम्पन्ने ब्राह्मणे कविहस्तिनि सुनीलैव स्वभावे च पण्डिता समदर्शिनः इहैव तैर्जितः सर्गो येषां साम्ये स्थितं मनः निर्दोषं समो ब्रह्म तस्मात् ब्रह्मणे महापुरुषे प्रियं प्राप्य नोद्विजेत् प्राप्य च प्रियं बुद्धिरसम्मूढो ब्रह्मविद्ब्रह्मणि स्थितः आज्ञस्पर्शेषसक्तात्मा विद्यत्यात्मनि यः सुखं ब्रह्मयोगयुक्तात्मा सुखमक्षयमस्मृते येहि संस्पर्शदा भोगा दुःखयोनय एव ते आद्यन्तवन्तभोगेय न केषु अनपेक्षुतः शक्नोति हैव यः सोढुं प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवमेवं संयुक्तः सुखी नरः ज्योतिरेव यः योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽपि गच्छति लभन्ते ब्रह्मनिर्वाणं ऋषयक्षेण कल्मषाः सर्वभूतैः रताः कामक्रोधवियुक्तानां यतीनां यतचेतसां यो ब्रह्मनिर्वाणं वर्तते विदितात्मनः अस्यां कृत्वा बहिर्बाह्यां चक्षुश्चैवान्तरे भ्रुवो प्राणापानो समो कृत्वा नासाभ्यन्तरायो यतेन्द्रियमनोबुद्धि मुनिर्मोक्षपरायणः यतेन्द्राभयक्रोधो यः सदा मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं शूद्रं सर्वभूतानां ज्ञात्वा मां शान्तिमुच्यते भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं शूद्रं सर्वभूतानां ज्ञात्वा मां शान्तिमुच्यते श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पञ्चमोऽध्यायः समाप्तः श्रीकृष्णार्पणमस्तु आत्मसंयमयोगो नाम षष्ठोऽध्यायः प्रारम्भः श्रीभगवानुवाच अनाश्रित कर्मफलं कार्यं कर्म करोति यः अनाश्रित कर्मफलं कार्यं कर्म करोति यः फलं सन्न्यासमिति प्राहु योगं तं विद्धि पाण्डव आरुह्य पुनर्योगं कर्म कारणमुच्यते यदा हिनेन्द्रियार्थेषु न कर्म समुषज्यते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदुच्यते बुद्धवेदात्मनात्मानम् आत्मानमवसादये आत्मैव आत्मनो बन्धुः आत्मैव विदुरात्मनः बन्धुरात्मा तनस्तस्य येनात्मैवात्मना जितः अनात्मनस्तु सदृते वर्तेतात्मैव सर्वतो वितरात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तदा मानावमानयो ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः योगी समलोष्टात्मनात्मनः सुहृन्मित्रायुदासीना मध्यस्थद्वेषबन्धुषु पापेषु समबुद्धिर्विशिष्यते योगी युञ्जीत सततम् आत्मानं रहसि स्थितः एकाकीयतमितात्मा निराशीरपरिग्रहः सुरोजेसे प्रतिष्ठाप्य स्थिरमासनमात्मनः तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रिय
योद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनिश्चयति सुखमार्गं जगं यत्तद्बुद्धिग्राह्यमतीन्द्रियं वेत्ति यत्र देवालयं लब्धा च परं लाभं मन्यते नाधिकं ततः तस्मिन् स्थितो न दुःखेन गुरुणापि विचार्यते अविद्या दुःखसंयोगा वियोगं योगसञ्चितं योक्तव्यो योगो यतो निश्चरति मनश्चञ्चलमस्थिरं प्रशान्तमनसंह्येनं योगिनं सकमुत्तमम् उपैतमात्मानं सर्वभूतानि चात्मनि योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वत्र मयि पश्यति यस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्य यो मां भजते कत्वमास्थितः सर्वदा वर्तमानोऽपि स योगी मयि वर्तते आत्मोपम्येन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वा स्थिरस्थिरं चञ्चलं मनः कृष्ण प्रमादिबलवदृढं तस्याहं निग्रहं मन्ये वायोर्विरासेन तु कौन्तेय वैराग्येन च तुल्यते असंशयात्मना योगा दुष्प्रापैति मे मतिः पश्चात्मना निरता संयोगमुपायितः अर्जुन उवाच अयति श्रद्धयोपेत योगाचरितमानसः सच्चिन्नो भयविभ्रष्टा चिन्ताभ्रमणसृजि अप्रतिष्ठो महाभावो विमूढो ब्रह्मणकले एतं मे संशयं कृष्ण चेतुमर्हस्य शेषतः सर्वत्र गोमः सर्वाणि भूतानि मत्सानि प्रपदाय सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकाः पुनस्तानि कल्पादौ सृजाम्यहं प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः लोकग्राममिमं पृष्ठमवसं प्रकृतेः सचमान्तानि कर्माणि निबध्नन्ति धनञ्जय उदासेन वदासेन महदङ्गं तेषु कर्मसु मया दक्षेण प्रकृतिः सूयते सचराचरं हेतुनानेन कौन्तेय जगति परिवर्तते अज्ञानन्ति मां मूढा मानिष्यं तन्माश्रितं परं भावमजानन्तो मम भूतं महेश्वरं मोक्षामोक्षकर्माणो मोक्षज्ञानानि चेतसः राक्षसीमासुरं चैव प्रभुजै मोहिनीं श्रिता मोहनं सर्वदेहिनास्य निद्राभि सन्निबध्नाति भारत सर्वं सुखे सञ्जयति रजत्कर्मणि भारत ज्ञानमावृत्य प्रमादे सञ्जयच्युत रजस्तमश्चाभिभूय सत्त्वं भवति भारत रजसत्त्वं तमश्चैव तमस्सत्त्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते प्रवृत्ति
అమ్మ అందరికీ గీతామోహన్ గోష్ఠ పెట్టారు PDF తీసుకోండి తెచ్చుకున్నాం जय भगवद गीते जय जय भगवद गीते हरिः कमल विहारिणी सुंदर सुपुनीते जय जय भगवद गीते कर्म सुमर्म प्रकाशिनी कामा
भक्त जनों के संकट, दास जनों के संकट शरण दूर करे। ओम जय जगदीश हरे। जो ध्यावे फल पावे, दुख बिन से मन का। स्वामी दुख बिन से मन का। सुख संपत्ति घर आवे, सुख संपत्ति घर आवे। कष्ट मिटे तन का। ओम जय जगदीश हरे। मात पिता तुम मेरी, शरण गहूँ मैं किसकी। स्वामी शरण गहूँ मैं किसकी। तुम बिन और न दूजा, प्रभु बिन और न दूजा। आस करूँ मैं किसकी। ओम जय जगदीश हरे। तुम पूर्ण परमात्मा, तुम अंतर्यामी। स्वामी तुम अंतर्यामी। पार ब्रह्म परमेश्वर, पार ब्रह्म परमेश्वर। तुम सबके स्वामी। ओम जय जगदीश हरे। तुम करुणा के सागर, तुम पालन करता। स्वामी तुम पालन करता। मैं मूरख खगामी। नाश हो, प्राणियों में सद्भावना हो, विश्व का कल्याण हो। गौ माता की जय हो। अपने गुरुदेव माता की जय हो। मैं सेवक तुम स्वामी, कृपा करो भरता। ओम जय जगदीश हरे। तुम हो एक अगोचर, सबके प्राणपति, सबके प्राणपति। किस विध मिलो दया में, किस विध मिलो दया में। तुमको मैं कुमती। ओम जय जगदीश हरे। दीन बंधु दुख हरता, ठाकुर तुम मेरे। स्वामी रक्षक तुम मेरे। अपने हाथ उठाओ, अपनी शरण लगाओ। द्वार पड़ा तेरे। जय जगदीश
सबके स्वामी अंतर्यामी पूरन कीजिए काज। देवकी नंदन तुमको वंदन रखते सबकी लाज। सबके स्वामी अंतर्यामी पूरन कीजिए काज। मन मंदिर में सजे बिहारी, मनमोहन तेरी छवि अति प्यारी। मन मंदिर में सजे बिहारी, मनमोहन तेरी छवि अति प्यारी। बंसी बजैया रास रचैया, तारनहार मेरे तुम ही के भैया। तुमसे बड़ा कहाँ कौन कन्हैया। श्री कृष्ण गोविंद हरे मुरारे, हे नाथ नारायण वासुदेवा। श्री कृष्ण गोविंद हरे मुरारे, हे नाथ नारायण वासुदेवा। देवकी नंदन तुमको वंदन रखते सबकी लाज। सबके स्वामी अंतर्यामी पूरन कीजिए काज। लीला परंपार तेरी तू माखन चोर कहावे। भवसागर से सबकी नैया तू ही पार लगावे। भक्तों का सहारा तू बांसुरी वाला, मथुरा के बसैया ओ नंद के लाला। तेरी भक्ति में नाचे सब ताता भैया। श्री कृष्ण गोविंद, श्री कृष्ण गोविंद हरे मुरारे, हे नाथ नारायण वासुदेवा। हे नाथ नारायण